नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे दानखण्डने शानतेजने अनयोः धात्वोः सन्नन्तयोः परस्मैपदे रूपाणि उक्तानि। यथा पठितम् अस्माभिः दानेरार्जवे इति वार्तिकेन आर्जवे अर्थे दानधातोः, शानेर्निशाने इति वार्तिकेन निशाने अर्थात तीक्ष्णीकरणे अर्थे शान धातोः सन प्रत्ययो भवति स्वार्थे मान बध दान शान्भ्यो दीर्घश्चाभ्यासस्य इति सूत्रेण। सनि धातुर्द्वित्वे अभ्यासकार्ये अभ्यासस्य दीर्घादेशे सन्यतः इति इत्वे तस्य इकारस्य दीर्घादेशे दान धातोः सन्नन्तः दीदांस इति धातुः जायते। शान धातोः शीशांस इति धातुः जायते। इमौ धातु स्वरितेतौ स्तः यथा उक्तम् इतो वहत्यन्ताः स्वरितेतः। दानखण्डने इत्यारभ्य वह प्रापणे इति धातुपर्यन्तं सर्वे धातवः स्वरितेतः सन्ति। स्वरितेत्वात् उभयपदिनः भवन्ति। तत्र केवलयोः दानखण्डने शानतेजने अनयोः प्रयोगो नास्ति। अर्थविशेषे अर्थात आर्जवे अर्थे दानधातोः निशाने अर्थे शानधातोः सन् भवति नित्यम्। अर्थान्तरेषु यथा उक्तं पूर्वम् अननुबन्धकाः चुरादयः एते भवन्ति। चुरादित्वात् स्वार्थिकः अणिच भवति, अण्यन्तो धातुः भवति, केवलस्य प्रयोगो नास्ति। अतः केवलस्य यत् स्वरितेत्वं तत् केवले अचरितार्थं सत् सन्नन्ताद् धातोः उभयपदं विदधाति। तेन सन्नन्ताद् धातोः स्वरितेत्वात् परस्मैपदे अपि रूपाणि भवन्ति, आत्मनेपदे अपि रूपाणि भवन्ति। तत्र परस्मैपदे द्वयोः अपि धातवोः रूपाणि विगते पाठे उक्तानि। अद्य प्रथमम् अनयोः एव धातवोः आत्मनेपदे रूपाणि वक्तव्यानि। तानि उच्यन्ते। दीदांश धातोः लटि लकारे दीदांसते दीदांसेते दीदांसन्ते दीदांससे दीदांसेथे दीदांसद्वे दीदांसे दीदांसावहे दीदांसामहे। एवमेव शीशांस धातोरपि लटि शीशांसते शीशांसेते शीशांसन्ते शीशांससे शीशांसेते शीशांसद्वे शीशांसे शीशांसावहे शीशांसामहे। लिटि जानन्ति एव प्रत्ययान्तात् अथवा अनेकाचः धातोः आम् भवति। आमः इति लिटः लुग् भवति। भूलिट् क्रीलिट् अस्लिट् इत्येतेषां त्रयाणाम् अनुप्रयोगो भवति। स्वरितेत यः धातुः ईत् यः धातुः वर्तते क्रियधातुः डुक्रियकरणे, तस्मात् परस्मैपदे अपि आत्मनेपदे अपि प्राप्ते आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रेण यदि आम् प्रत्यय प्रकृतिभूतः धातुः परस्मैपदी तदा क्रियधातोः अपि परस्मैपदमेव भवति। आम प्रत्यय प्रकृतिभूतः धातुः
यदि आत्मनेपदी तर्हि क्रियधातोः आत्मनेपदं भवति। अत्र आत्मनेपदे रूपम् उच्यते। दीदांश शीशांश इति आत्मनेपदे स्तः, अतः आत्मनेपदे अनुप्रयोज्यमानस्य क्रियः आत्मनेपदे प्रयोगो भवति। यदा परस्मैपदे रूपाणि उक्तानि यदा परस्मैपदे प्रयोगः कृतः तर्हि आत्मनेपदे रूपाणि भवन्ति दीदांसां चक्रे दीदांसां चक्राथे चक्राते दीदांसां चक्राते दीदांसां चक्रिरे दीदांसां चक्रिषे दीदांसां चक्राथे दीदांसां चक्रिढ्वे दीदांसां चक्रे दीदांसां चक्रिवहे दीदांसां चक्रिमहे। एवं भूलित् इत्यनुप्रयोगे अस्लित् इत्यनुप्रयोगे च तयोः धात्वोः परस्मैपदित्वात् भूलित् इत्यनुप्रयोगे दीदांसां बभूव शीशांसां बभूव। अस्लित् इत्यनुप्रयोगे दीदांसा मास शीशांसा मास इत्यादीनि रूपाणि भवन्ति। अग्रे लुटि लकारे दीदांस धातोः दीदांसिता दीदांसितारौ दीदांसितारः दीदांसितासे दीदांसितासाथे दीदांसिताद्वे दीदांसिताहे दीदांसितास्वहे दीदांसितास्महे। शीशांस धातोः शीशांसिता शीशांसितारौ शीशांसितारः शीशांसितासे शीशांसितासाथे शीशांसिताद्वे शीशांसिताहे शीशांसितास्वहे शीशांसितास्महे। तथैव लिटि लकारे दीदांश धातोः दीदांशिष्यते दीदांशिष्येते दीदांशिष्यन्ते दीदांशिष्यसे दीदांशिष्येते दीदांशिष्यद्वे दीदांशिष्ये दीदांशिष्यावहे दीदांशिष्यामहे। शीशांस धातोः शीशांशिष्यते शीशांशिष्येते शीशांशिष्यन्ते शीशांशिष्यसे शीशांशिष्येते शीशांशिष्यद्वे शीशांशिष्ये शीशांशिष्यावहे शीशांशिष्यामहे। लोटि लकारे दीदांसस्य दीदांसतां दीदांसेतां दीदांसन्तां दीदांसस्व दीदांसेथां दीदांसध्वं दीदांसै दीदांसावहै दीदांसामहै। शीशांस धातोः शीशांसतां शीशांसेतां शीशांसन्तां शीशांसस्व शीशांसेथां शीशांसध्वं शीशांसै शीशांसावहै शीशांसामहै। लङि दीदांस इत्यस्य अदीदांसत अदीदांसेताम् अदीदांसन्त अदीदांसथाः अदीदांसेथाम् अदीदांसध्वम् अदीदांसे अदीदांसावहि अदीदांसामहि। शीशांस धातोः अशीशांसत अशीशांसेताम् अशीशांसन्त अशीशांसथाः अशीशांसेथाम् अशीशांसध्वम् अशीशांसे अशीशांसावहि अशीशांसामहि। विधिलिंगी दीदांसेत दीदांसेयातां दीदांसेरन् दीदांसेथाः दीदांसेयातां दीदांसेध्वम् दीदांसेय दीदांसेवहि दीदांसेमहि। शीशांस इत्यस्य शीशांसेत शीशांसेयातां शीशांसेरन् शीशांसेथाः शीशांसेयातां शीशांसेध्वम् शीशांसेय शीशांसेवहि शीशांसेमहि। आशीर्लिंगी
दीदांश धातोः दीदांसि शिष्ट दीदांसि श्रियास्तां दीदांसि श्रीरन् दीदांसि शिष्ठाः दीदांसि श्रियास्थां दीदांसि श्रीध्वं दीदांसि श्रिय दीदांसि श्रीवहि दीदांसि श्रीमहि। शीर्षांश धातोः शीर्षांसि शिष्ट शीर्षांसि श्रियास्तां शीर्षांसि श्रीरन् शीर्षांसि शिष्ठाः शीर्षांसि श्रियास्तां शीर्षांसि श्रीध्वं शीर्षांसि श्रिय शीर्षांसि श्रीवहि शीर्षांसि श्रीमहि। लुङि लकारे दीदांस इत्यस्य अदीदांसिष्ट अदीदांसिषाताम् अदीदांसिषत अदीदांसिष्ठाः अदीदांसिषाताम् अदीदांसिध्वम् अदीदांसिध्वम् पक्षान्तरे अदीदांसिषि अदीदांसिष्वहि अदीदांसिष्महि। शीर्षांस धातोः अशीर्षांसिष्ट अशीर्षांसिषाताम् अशीर्षांसिषत अशीर्षांसिष्ठाः अशीर्षांसिषाताम् अशीर्षांसिध्वम् अशीर्षांसिध्वम् अशीर्षांसिषि अशीर्षांसिष्वहि अशीर्षांसिष्महि। लृङि अदीदांसिष्यत अदीदांसिष्येताम् अदीदांसिष्यन्त अदीदांसिष्यथाः अदीदांसिष्येताम् अदीदांसिष्यध्वम् अदीदांसिष्ये अदीदांसिष्यावहि अदीदांसिष्यामहि। शीर्षांस इत्यस्य अशीर्षांसिष्यत अशीर्षांसिष्येताम् अशीर्षांसिष्यन्त अशीर्षांसिष्यथाः अशीर्षांसिष्येताम् अशीर्षांसिष्यध्वम् अशीर्षांसिष्ये अशीर्षांसिष्यावहि अशीर्षांसिष्यामहि। एवं आत्मनेपदे अपि अनयोः धातोः रूपाणि उक्तानि। एतानि रूपाणि भवन्ति दानधातोः आर्जवे अर्थे शानधातोः निशाने अर्थे। अन्यस्मिन् अर्थे यथा दानधातोः खण्डनम् अर्थः अस्ति तस्मिन् अथवा ततोपि अन्यस्मिन् अर्थे। धातुपाठे तु उदाहरणतया अर्थः उच्यते। धातुपाठे यः अर्थः निर्दिष्टः स एव अर्थः इति नास्ति। ततः भिन्नाः अन्ये अपि अर्थाः भवन्ति धातूनाम् अनेकार्थत्वात्। अन्येष्वपि अर्थेषु इमौ धातु गुपादिवत् अननुबन्धकाः चुरादयः सन्ति। अतः चुरादिपाठात् चुरादिभ्यो णिच् इति स्वार्थिके णिचि णिजन्तो धातुर्जायते। दानधातुः णिजन्तः दानिः शानधातोः णिजन्तः शानिः। तयोः रूपाणि दानधातोः लटि दानयति लिटि दानयाञ्चकार लुटि दानयिता लृटि दानयिष्यति लोटि दानयतु लङि अदानयत् विधिलिङि दानयेत् आशीर्लिङि दान्यात्। लुङि निःसृदृशुभ्यः कर्तरि चङ् इति क्लेशस्थाने चङादेशे चङ् इति धातोर्द्वित्वे अभ्यासकार्ये अभ्यासे सन्बद्भावे न सन्यतः इति अकारस्य इत्वे दीर्घो लघो इति दीर्घे पूर्वं द्वित्वात् पूर्वं णौ चङ्युपधायाः ह्रस्वः इति उपधायाः आकारस्य ह्रस्वः अकारादेशः क्रियते। अतः लुङि धानधातोः ण्यन्तस्य रूपं भवति अदीदनत् एवं शानधातोः अशीशनत्। लृङि अदानयिष्यत् अशानयिष्यत् एवं ण्यन्तस्य रूपाणि। तत्र कानिचन रूपाणि अत्र लिखितानि सन्ति। दीदांश धातोः दीदांशति दीदांशते उभयपदे। शीर्षांश धातोः शीर्षांसति शीर्षांसते अर्थविशेषे सन्
वार्तिक निर्दिष्टे अर्थे भवति दानेरार्जवे शानेर्निशाने अन्यत्र यस्मिन् अर्थे सन भवति ततः भिन्ने अर्थे चुरादिपाठात् एतौ धातु ण्यन्तौ भवतः तण्यन्तस्य रूपाणि उक्तं लटि दानयति शानयति इति तथैव अन्येष्वपि लकार्येषु भवतु अनयोः धात्वोः रूपाणि पूर्णतया उक्तानि अतः अग्रे धातुरस्ति डुपचष् पाके स्वरिते तो वर्तते वहन्त्यन्ताः सर्वे धातवः स्वरितेतः स्वरितेत्वात् उभयपदिनः डुपचष् इत्यत्र आदेः डु इत्यस्य इत्संज्ञा आदिर्यं टुडवः अन्त्यस्य षकारस्य इत्संज्ञा अलन्त्यं षकारात् पूर्वस्य अकारस्य इत्संज्ञा उपदेशे जननासिक इत् तेषां सर्वेषां लोपः चकारान्तः पच धातुः वर्तते अयं पच धातुः अनिट् अस्ति अनिट् कारिकासु शक्लृ पच मुच रिच वच विच सिच प्रच्छ त्यज निजिर भजा ककारान्तेषु एक एव वर्तते शक् धातुः ततः चकारान्तेषु ये धातवः सन्ति अनिटः तेषु प्रथमः अयं पच धातुः अस्ति पच धातोः लटि परस्मैपदे पचति पचतः पचन्ति पचसि पचथः पचथ पचामि पचावः पचामः आत्मनेपदे पचते पचेते पचन्ते पचसे पचेथे पचध्वे पचे पचावहे पचामहे लिटि धातुर्द्वित्वे अभ्यास कार्ये हलादिशेषे प्रथम पुरुषैक वचने हणलि उपधाया आकारस्य वृद्धौ आकारे रूपं भवति पपाच अतुषादिषु अतः एक हल मध्ये नादेशादेर लिटि इति एत्वाभ्यास लोपेन रूपाणि भवन्ति पेचतुः पेचुः प्रथम पुरुषे त्रिषु वचनेषु रूपाणि पपाच पेचतुः पेचुः मध्यम पुरुषैक वचने खलि एकाच उपदेशेनुदात्तात् इति इडागम निषेधे पुनः क्रादिनियमेन नित्ये इडागमे प्राप्ते तम बाधित्वा आकारवान् धातुः वर्तते पच अतः उपदेशे त्वतः इति खलः इडागम निषेधे तमपि बाधित्वा भारद्वाज नियमेन ऋडितो भारद्वाजस्य इत्यनेन विकल्पेन भवति इडागमः वेदन्तादेव थलो नेट् भारद्वाजस्य मतेन अन्येषां तु भवत्येव भारद्वाजमते तेन इडागम पक्षे थलि च शेटि इति एत्वाभ्यास लोपे पेचित पेचिथ इति रूपम् एत्वाभ्यास लोपौ न भवतः इडागमा भावे शेटि थलि एव भवतः इडागमा भाव पक्षे प पच थ चकारस्य चोकुः इति कुत्वे ककारे पपक् थ इति रूपम् तद रूपद्वयम् अत्र ग्रन्थे लिखितं डुपचस्पाके पचति पचते लटि अग्रे पेचिथ पपक्थ इडागम विकल्पो दर्शितः इडागम पक्षे एत्वाभ्यास लोपोपि दर्शितः इडागमा भावे एत्वाभ्यास लोपयोरभावः एवं च परस्मैपदे लिटि रूपाणि भवन्ति पपाच पेचतुः पेचुः पेचिथ पपक्थ पेचथुः पेच पपाच पपच पेचिव पेचिम आत्मनेपदे पेचे पेचाते पेचिरे पेचिषे पेचाथे पेचिद्वे पेचे पेचिवहे पेचिमहे तत्र तु क्रादिनियमेन सर्वेषु बलादि प्रत्ययेषु इडागमः भवति नित्यम् लुटि पक्ता निट् धातुः अस्ति तासा इडागमो नास्ति चकारस्य कुत्वं भवति पक्ता पक्तारौ पक्तारः पक्तासि पक्तास्थः पक्तास्थः पक्तास्मि पक्तास्मः पक्तास्मः आत्मनेपदे पक्ता पक्तारौ पक्तारः पक्तासे पक्तासाथे पक्ताद्वे
पक्ताहे पक्तास्महे पक्तास्महे। लिटि स्यस्य इडागम निषेधे पच स्यति चकारस्य कुत्वे ककारात् परस्य सकारस्य आदेश प्रत्यययोः इति षत्वे कषयोर्योगे क्ष इति रूपे जायमाने रूपाणि भवन्ति। परस्मैपदे पक्ष्यति पक्ष्यतः पक्ष्यन्ति पक्ष्यसि पक्ष्यतः पक्ष्यथ पक्ष्यामि पक्ष्यावः पक्ष्यामः। आत्मनेपदे पक्ष्यते पक्ष्येते पक्ष्यन्ते पक्ष्यसे पक्ष्येथे पक्ष्यद्वे पक्ष्ये पक्ष्यावहे पक्ष्यामहे। लोटि परस्मैपदे पचतु पचतात् पचतां पचन्तु पच पचतात् पचतं पचत पचानि पचाव पचाम। आत्मनेपदे पचतां पचेतां पचन्तां पचस्व पचेतां पचध्वं पचै पचावहै पचामहै। लङि परस्मैपदे अपचत अपचताम् अपचन् अपचः अपचतम् अपचत अपचम अपचाव अपचाम। आत्मनेपदे अपचत अपचेताम् अपचन्त अपचथाः अपचेथाम् अपचध्वम् अपचे अपचावहि अपचामहि। विधिलिङ्गि परस्मैपदे पचेत् पचेतां पचेयुः पचेः पचेतं पचेत पचेयं पचेव पचेम। आत्मनेपदे पचेत पचेयातां पचेरन् पचेथाः पचेयाथां पचेध्वं पचेय पचेवहि पचेमहि। आशीर्लिङ्गि परस्मैपदे पच्यात् पच्यास्तां पच्यासुः पच्याः पच्यास्तं पच्यास्त पच्यासं पच्यास्व पच्यास्म। आत्मनेपदे पक्षिष्ट पच सी स त स्युडागम विशिष्टस्य प्रत्ययस्य इडागम निषेधे एकाच उपदेशेनुदात्तात् इति चकारस्य चोकुः इति कुत्वे ककारात् परस्य सकारस्य षत्वे कषयोः योगे क्ष इति रूपे ईकारात् परस्य सुटः सकारस्य षत्वे तस्मात् परस्य तकारस्य ष्टुत्वेन टकारे। पक्षिष्ट पक्षीयास्तां पक्षीरन् पक्षिष्ठाः पक्षीयास्तां पक्षीध्वं पक्षीय पक्षीवहि पक्षीमहि। लुङि अपाक्षित अपाक्ताम् अपाक्षुः अपाक्षीः अपाक्तम् अपाक्त अपाक्षम अपाक्षुव अपाक्ष्म। तासि तमि ते परे सकार लोपो भवति तत्र चकारस्य कुत्वं भवति अपाक्ताम् इत्यादि रूपाणि। यत्र जलपरः नास्ति तत्र सिजलोपो न भवति। सिचि परे चकारस्य कुत्वे ककारे ककारात् परस्य सकारस्य षत्वं कषयोः योगे क्ष इति रूपे रूपाणि उक्तानि। आत्मनेपदे अपक्त अपक्षाताम् अपक्षत अपक्थाः अपक्षाथाम् अपग्ध्वम् अपक्षि अपक्षुवहि अपक्ष्महि। लृङि परस्मैपदे अपक्षत अपक्ष्यताम् अपक्षन् अपक्ष्यः अपक्ष्यतम् अपक्ष्यत अपक्ष्यम अपक्ष्याव अपक्ष्याम। आत्मनेपदे अपक्ष्यत अपक्ष्येताम् अपक्ष्यन्त अपक्ष्यथाः अपक्ष्येताम् अपक्ष्यध्वम् अपक्ष्ये अपक्ष्यावहि अपक्ष्यामहि। एवं च उभयपदिनः पच धातोः रूपाणि सर्वाणि उक्तानि। भवतु अत्रैव पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।